सर्वेभ्यः सादरं नमांसि। शिक्षाशास्त्री द्वितीयवर्षस्य समसामयिकभारतं शिक्षा च इत्यस्य तृतीयपत्रस्य पाठशिक्षणे भवतां सर्वेषामपि हार्दम् अभिनन्दनम्। वयम् अद्य 3.8 राष्ट्रीय ज्ञान आयोगः अर्थात नेशनल नॉलेज कमीशन 2006 तः 2009 इत्यस्मिन् सन्दर्भे पठिष्यामः। चर्चनीयांशाः सन्ति संरचना संस्थापनायाः कारणानि, पाठ्यक्रमः अनुप्रयुक्तमुख्यबिन्दवः च। सर्वप्रथमं संरचना सन्दर्भे पश्यामः। संरचना 2 अक्टूबर 2005 तः 2 अक्टूबर 2008 पर्यन्तकालः आयोगाय प्रदत्तः आसीत्। तत्र प्रधानमन्त्रिणः डॉक्टर मनमोहन सिंहस्य कार्यकाले एतस्य राष्ट्रीय ज्ञान आयोगस्य संरचना अभवत्। 13 जून 2005 तमे वर्षे एतस्य गठनम् अभवत्। पुनः सैम पित्रोदा महोदयः एतस्य राष्ट्रीय ज्ञानायोगस्य अध्यक्षः आसीत्। भारतीय युववर्गः लाभान्वितः भवेत् तदर्थम् एतस्य ज्ञान आयोगस्य विशिष्य संरचना जाता आसीत्। विशिष्य 25 वर्षवयो न्यूनवर्गस्य कृते अर्थात 25 वर्षतः न्यूनवर्गीयाः न्यूनवयोवर्गीयाः ये जनाः अर्थात युवकाः युवानः आसन् अर्थात 55 कोटिः प्रायेण तस्मिन् काले युवानः आसन्। तेषां विषये विशिष्य विमर्शं कृत्वा एतस्य राष्ट्रीय ज्ञान आयोगस्य संरचना करणीया इति चिन्तितमासीत्। ज्ञानम् अर्थात सुशासनेन कृषकेभ्यः जलसंसाधनानि अर्थात सुशासन व्यवस्था भवेत्, तदा तस्यां व्यवस्थायां कृषकाणां कृते जलसंसाधनानि भूमिप्रकार उर्वरकज्ञानम् एतादृशं भवेत्। द्वितीयं छात्रेभ्यः उत्तमविद्यालय महाविद्यालय व्यवस्था शिक्षा व्यवस्था च भवेत्, येन ज्ञानवृद्धिः भवेत्। पुनः उत्तमोद्योगप्रदानम् अर्थात ये युवानः उत्तमं शिक्षणं प्राप्नुवन्ति तेषां कृते उत्तमस्य उद्योगस्य प्रदानमपि क्रियेत। पुनः वैज्ञानिकेभ्यः उत्तमसाधनानि येन वैज्ञानिकाः उत्तमं अनुसन्धानं कर्तुं शक्नुयुः तदर्थं तेषां कृते उत्तमानि संसाधनानि दास्यन्ते। पुनः पुस्तकालयप्रयोगशालाः अपि भविष्यन्ति। एतद् संरचनासन्दर्भे एतस्मिन् विषये चर्चितमासीत्। अधुना इतः परम् उद्योगेभ्यः दक्षश्रमशक्तिः अर्थात् उद्योगाः यदि करणीयाः तदा तत्र दक्षता भवेत् सर्वेषां, तदर्थं श्रमशक्तिः अपि तेषु भवेत्। उद्योगनिमित्तं युवानः दक्षाः स्युः एकं, द्वितीयं तेषां श्रमशक्तिः अर्थात् ते कठिनपरिश्रममपि कर्तुं प्रभवेयुः तदर्थमपि अत्र विशिष्य अवधानं कृतमासीत्। इतोपि समाजे सशक्ततायाः बोधः अर्थात समाजः सशक्तः भवेत् अथवा समाजः सशक्तः अस्ति तादृशं बोधपुरस्सरम् अत्र समाजे ज्ञान आयोगस्य संरचनायाः प्रभावः समाजे भवेत् तथा प्रयासः अत्र कृताः आसन्। पुनः पञ्च प्रमुखविषयाः अत्र केन्द्रिताः आसन्। तत्र सर्वप्रथमं ज्ञानस्य सुलभता अर्थात राष्ट्रीय ज्ञान आयोगस्य आधारेण सर्वेषां यूनां कृते ज्ञानस्य सुलभप्राप्तिः भवेत्, ते सुलभतया ज्ञानं प्राप्तुं शक्नुयुः। द्वितीयं सिद्धान्ताः अर्थात यूनां सिद्धान्तानां विषये विशिष्य ज्ञानं भवेत्, न केवलं व्यावहारिकं ज्ञानं भवेत् अपितु सिद्धान्ताः अपि ते बुध्यन्ते अथवा ते जानीयुः सिद्धान्तान्, तादृशः प्रयासः अपि अत्र कृतः आसीत्। इतोपि रचना अर्थात ज्ञानम् अपि भवेत्, सिद्धान्तबोधः अपि स्यात्, रचनासन्दर्भे अपि तेषां क्रियेटिविटी अपि भवेत्, तदर्थं पुनः उपयोगः अपि भवेत्। यस्य ज्ञानस्य प्राप्तिं युवानः कुर्वन्ति तस्य ज्ञानस्य विषये तेषां सुलभज्ञानं सिद्धान्तज्ञानं रचना क्रियेटिविटी अपि भवेत्, अपि च उपयोगः अपि भवेत्, जीवने पठितस्य उपयोगं कर्तुं प्रभवेयुः तादृशः प्रयासः अपि अत्र कृतः आसीत्। पुनः च अन्तिमम् आसीत् सेवाकार्यं व्यवस्था च। एतत् सर्वं ज्ञानं प्राप्य तेषु सेवाकार्यस्य भावः भवेत्, व्यवस्थामपि ते जानीयुः।
कीदृशी व्यवस्था कस्य कार्यस्य कृते अपेक्षिता तादृशः प्रयासः अपि अत्र कृतः आसीत्। पुनः राष्ट्रीय ज्ञान आयोगस्य एकं प्रारूपम् अत्र प्रदर्श्यते। कीदृशी संरचना दशा दिशा आसीत् तत्र प्रधानमन्त्री प्रमुखः, योजना आयोगः, मन्त्री, राज्यमन्त्री च, राष्ट्रीय ज्ञान आयोगः, अध्यक्षः, सदस्यः, कार्यदलः एवं सम्पूर्णस्य राष्ट्रीय ज्ञान आयोगस्य संरचना अत्र कृता आसीत्। अधुना संस्थापनायाः कानि कानि कारणानि आसन् तत्र पश्यामः तर्हि देशस्थ ज्ञानराशेः उपयोगेन 21वीं शताब्दस्य आह्वानानां सम्मुखीकरणम अर्थात अस्मिन 21वीं सदी में जो चुनौतियां भारत के सामने हैं वो देशस्थ ज्ञान राशेः उपयोगेन देशे विद्यमानस्य ज्ञानस्य उपयोगेन साहाय्येन वा तेषाम् आह्वानानां सम्मुखीकरणं दूरीकरणं। द्वितीयं ज्ञानवान समाजस्य रचनायै समाजः ज्ञानवान स्यात् समुचितस्य समाज ज्ञानवान समाजस्य स्थापना भवेत् तदर्थमपि एतस्य ज्ञानायोगस्य रचना कृता आसीत्। अपरं समाजे ज्ञानक्षेत्रे स्पर्धामय वातावरणम् अधुना स्पर्धामयं युगमस्ति। सर्वत्र न केवलं ज्ञानक्षेत्रे अपितु उद्योगक्षेत्रे भिन्न भिन्न वृत्तिक्षेत्रे मानसिकता अथवा संगठन संरचना इत्यादिषु भिन्न भिन्न विविध समुदायेषु सर्वत्रापि स्पर्धामयं युगमस्ति। अतः समाजे ज्ञानक्षेत्रे स्पर्धामय वातावरणम् अस्ति। तस्य सामुख्यम् अस्माकं युवानः कर्तुं प्रभवेयुः। तादृशः प्रयासः अत्र कृतः आसीत्। विज्ञान तकनीकी युगं विज्ञानस्य तकनीकी युगम् अपि तकनीकेः च युगमस्ति। अतः विज्ञानस्य तकनीकेः च उपयोगम् अपि युवानः जानीयुः। बौद्धिक सम्पद अधिकारक्षेत्रेषु प्रबन्धनस्य अभावः अस्माकम् अत्र महती बौद्धिक सम्पद् अस्ति अस्माकं देशे राष्ट्रे तस्य उपयोगः कथं कर्तुं शक्येत तदर्थं योजकस्तत्र दुर्लभः इति दशा दिशा आसीत्। अतः समुचित दिशा भवेत् येन बौद्धिक सम्पद अस्माकं पार्श्वे या अस्ति तस्याः सदुपयोगः भवेत्। पुनः कृषि उद्योगादिषु ज्ञानस्य उपयोगः अर्थात् कृषिक्षेत्रे उद्योगादिषु क्षेत्रेषु अपि ज्ञानस्य उपयोगः कर्तुं शक्येत तदर्थं प्रयासः निरन्तरं क्रियमाणः आसीत् अथवा कर्तव्यः आसीत्। तदर्थम् एतस्य राष्ट्रीय ज्ञानायोगस्य संरचना अभवत्। पुनः च नागरिकेभ्यः प्रभावपूर्ण पारदर्शी उत्तरदायित्व युक्त सेवा प्रदानम् अर्थात नागरिकाणां कृते प्रभावपूर्ण पारदर्शी उत्तरदायित्व युक्त सेवा प्रदानम्। या काः अपि सेवाः सर्वकारपक्षतः नागरिकाणां कृते भवेत् तत्र प्रभावपूर्णता एकम् अस्ति, पारदर्शिता अपि द्वितीयमस्ति। एकस्य कृते भिन्नम् अपरस्य कृते भिन्नं तादृशं न, सर्वमपि कार्यं पारदर्शी रूपेण यूनां कृते भवेत्। उत्तरदायित्वमपि तेषां भवेत्, सर्वकारस्य अपि भवेत्। युक्तसेवा प्रदानं पुनः तत्सम्बद्धं सेवाः याः सन्ति सेवाकार्याणि सन्ति तेषां परिपालनम् अपि समुचितरीत्या भवेत्। पुनः पाठ्यक्रमः कीदृशः चेत् भाषा, स्वास्थ्यं, संचारशिक्षा, पर्यावरण, व्यावसायिक शिक्षा, तकनीकी शिक्षा, चिकित्सा शिक्षा, पुनः विधि शिक्षा एतानि क्षेत्राणि पाठ्यक्रम संदर्भे। पुनः प्रबन्धनस्य शिक्षा, अभियांत्रिकी शिक्षा, अपि च विज्ञान शिक्षा, कृषि शिक्षा, दूरस्थ शिक्षा, आधारभूत शिक्षा, अनुसंधानम् एतानि कार्याणि पाठ्यक्रम संदर्भे अस्माकं समक्षे राष्ट्रीय ज्ञान आयोग आधारेण प्रतिपादितानि आसन्। पुनः अनुप्रयुक्त मुख्यबिन्दवः के आसन् येषां बिन्दूनां येषां विषयाणां परिचर्चा तत्र अभवत्। ते बिन्दवः के आसन् तत्र सर्वादौ विचारः कृतः आसीत् यत् अवधान योग्य प्रमुख क्षेत्र परिचयः येषु येषु क्षेत्रेषु अधुना पर्यन्तम् इतः पूर्वम् अवधानं न जातं तस्मिन् क्षेत्रे तेषु तेषु क्षेत्रेषु अधुना अवधानं करणीयं, तेषां क्षेत्राणां परिचयः इतः परं प्राप्तव्यः। पुनः विविध हितैषीणां परिचयः, ये हितकारकाः हितैषिणः जनाः सन्ति अथवा वैज्ञानिकाः स्युः, चिकित्सकाः स्युः, कर्मकराः स्युः, अन्यविधवा क्षेत्राणि यानि सन्ति तेषां विशेषज्ञाः केचन हितैषिणः सन्ति ये अधुना पर्यन्तं सम्मुखे अथवा येषां
प्राकट्यं समाजस्य समक्षे नाभवत् तेषां परिचयं प्राप्य क्षेत्रस्थ मुख्यविषयस्य येषाम् अवबोधः अस्ति स्वस्य स्वस्य क्षेत्रेषु ये दक्षाः सन्ति विशेषज्ञाः सन्ति तेषां परिचयं प्राप्य तेषां लाभस्वीकरणं भवेत्। पुनः कार्यदलरचना कार्यशालानां गोष्ठीनां च आयोजनं कार्यदलस्य रचना भवेत् यः एतत् सम्पूर्णं कार्यं सञ्चालयेत्। पुनः कार्यशालानां गोष्ठीनां च आयोजनं भवेत् यत्र केचन निष्कर्षाः प्राप्ताः स्युः सम्बद्धघटकैः हितैषिभिः सह विचारविमर्शः। पुनः तत्तद् क्षेत्रसम्बद्ध तत्तद् कार्यदल कार्यशाला गोष्ठी एतद् विषयसम्बद्ध ये विशिष्य हितैषिणः सन्ति तैः सह विचारविमर्शं कृत्वा कश्चन निष्कर्षः उत्तमः प्राप्तः भवेत् येन राष्ट्रविकासः शिक्षाविकासः क्षेत्रविकासः सामाजिकविकासः अस्माकं सर्वविध उन्नतिपथम् आगच्छेत् तादृशः प्रयासः अत्र क्रियेत। प्रशासनिकमन्त्रालयैः योजनायोगैः सह विचारविमर्शः अर्थात् प्रशासनिकमन्त्रालयाः ये सन्ति तैः सह पुनः योजनानिर्मातारः योजना आयोगः ये के अपि सन्ति तत्तद् विषयसम्बद्धाः तत्तद् क्षेत्रसम्बद्धाः ये सन्ति तैः सह अपि विचारविमर्शः परामर्शः भवेत्। पुनः राष्ट्रीयज्ञानायोगस्य अध्यक्षपक्षतः प्रधानमन्त्रिणं प्रति प्रेष्यमाणानां पत्राणां संस्तुतिनिर्धारणाय राष्ट्रीयज्ञानायोगे परिचर्चा अर्थात् राष्ट्रीयज्ञानायोगस्य अध्यक्षपक्षतः राष्ट्रीयज्ञानायोगस्य यः अध्यक्षः अस्ति तस्य पक्षतः प्रधानमन्त्रिणं प्रति यानि कानि अपि प्रेष्यमाणानि पत्राणि भवन्ति यानि कानि अपि पत्राणि प्रेष्यन्ते तेषां संस्तुतिं प्राप्तुं तेषां संस्तुतिं निर्धारयितुं राष्ट्रीयज्ञानायोगे चर्चा परिचर्चा यथा कालं समय समय जायमाना भवेत् निरन्तरं प्रवर्तेत। यथा प्रधानमन्त्री नाम्ना पत्रं प्रमुखसंस्तुतयः आरम्भिकाः उपायाः वित्तीय आवश्यकतादीनां वर्णनेन सह सम्बद्धविस्तृतप्रपत्राणि इत्यादीनां समावेशः अपि तत्र भवेत्। प्रधानमन्त्रिणः कृते किमपि पत्रं प्रेषणीयं तद् प्रमुखसंस्तुतयः प्रमुखपरामर्शाः विचाराः ये कृताः तेषां बिन्दूनां परिपालनाय अग्रे कार्यप्रवर्तनाय तादृशं कार्यम् आरम्भिकाः उपायाः ये चिन्तिताः सन्ति तत्सन्दर्भे विचारविमर्शनिमित्तं पत्रप्रेषणं वित्तीय आवश्यकतादीनां वर्णनेन सह एतदर्थम् उपायानां प्रयोगे आनेतुं वित्तीयसाहाय्यं यत्किमपि आवश्यकं भविष्यति तत्सम्बद्धम् एकं सम्पूर्णमपि प्रारूपं सज्जीकृत्य उपस्थापनं क्रियेत। पुनः संस्तुतीनां राज्यसर्वकार समाज अन्यहितधारकान् च प्रति प्रापणम् याः संस्तुतयः प्राप्ताः सन्ति प्रधानमन्त्रीपक्षतः याः संस्तुतयः प्राप्ताः सन्ति अथवा अधिकारिणां पक्षतः याः संस्तुतयः प्राप्ताः सन्ति तेषां विषये ये अन्यहितैषिणः समाजे जनाः सम्पर्किताः सन्ति तेषां सूचना तान् प्रति प्रापणमपि एकं कार्यं भवेत्। पुनः प्रधानमंत्री कार्यालयस्य तत्त्वावधाने संस्तुतिषु अनुपालनस्य आरम्भः अर्थात प्रधानमंत्री कार्यालयस्य तत्त्वावधाने प्रधानमंत्री कार्यालय पक्षतः ये निर्देशाः आगच्छन्ति संस्तुतिषु ते तेषाम् अनुपालनं करणीयम् अथवा ते अनुपालिताः भवेयुः तस्य अधुना आरम्भः करणीयः। पुनः प्रस्तावानां विषये संस्तुतीनां समन्वयनम् अनुपालनं च अर्थात् ये नूतनाः प्रस्तावाः संस्तुताः भवन्ति अनुशंसिताः भवन्ति तेषां समन्वयनं पुनः अनुपालनस्य अपि काचित् कार्यप्रणाली विरचनीया। एवम् अस्मिन् सन्दर्भे राष्ट्रीयज्ञानायोगसन्दर्भे वयं चर्चां कृतवन्तः। पाठ्यक्रमः अस्माभिः दृष्टः संस्थापनायाः कानि कानि कारणानि आसन् राष्ट्रीयज्ञानायोगः एतस्य प्रारूपं संरचना कीदृशी पुनः पञ्च प्रमुखविषयाः आसन् अपि च राष्ट्रीयज्ञानायोगः संरचना किमर्थं किम् उद्दिश्य अभवत् एतत् सर्वमपि अस्माभिः विचारितं। विशिष्य संक्षिप्तरूपेण एतत् अस्माकं समक्षे अस्ति। इतोपि प्रयासेन वयं सम्बद्धसाहित्यद्वारा अस्मिन् विषये इतोपि ज्ञातुं प्रभवामः। चर्चायै भवतां समक्षे स्थापितं तावत् विरमामः। धन्यवादः। अग्रिमे पाठशिक्षणे मिलामः।
नमस्कारः।